ఆరోగ్యకరమైన జీవితానికి ఒక శక్తివంతమైనటువంటి స్తోత్రముగా అన్ని విజయాలకు అధిపతి అయినటువంటి ఆ సూర్యభగవాను స్తుతిస్తూ చేసినటువంటి స్తోత్రము ఆదిత్య హృదయము రావణుడితో యుద్ధం చేస్తున్నప్పుడు రాముడు అలిసిపోయి కలవరపడినప్పుడు అగస్త్య మహాముని శ్రీరాముడికి శక్తివంతమైనటువంటి స్తోత్రాన్ని ఉపదేశించడం జరిగింది भक्तितो आदित्यहृदयम् स्तोत्राणि अर्धन्तो सहाकम् ततो युद्धपरिश्रान्तम् समरे चिन्तया स्थितम् रावणं चाक्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्या प्रवीत्रामं अगस्त्यो भगवान् ऋषिः राम राममहाबाहु शृणु गुह्यम् सनातनम् सर्वानरे वत्सा समरे विजयिष्यसि आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् जियावहम् जपे नित्यम् अक्षीयं परमम् शिवम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ता शोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्वविवस्वन्तम् भास्करम् भुवनेश्वरम् भास्करम् भुवनेश्वरम् सर्वदेवात्मको हीशा तेजस्वी रश्मिभावनः लोकान्पातिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमोह्यपाम्पतिः पितरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषागभस्तिमान् गभस्ति सुवर्णसदृशो भानुः हिरण्यरेतादिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शिम्भुः त्वष्टामाताण्डकोंसुमान् हिरण्यगर्भः तपनो भास्करो रविः अग्निगर्भूदितेः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदि रुग्यजुः सामपारगः घनावृष्टिरपां मित्रः ्यवीथी प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभूद्भवः नक्षत्रग्रहताराणा अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानाम् पतये दिनाधिपतये नमः दिनाधिपतये नमः जयाय जय जेया भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांसो आदित्याय नमो नमः आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबूधाय मार्ताण्डाय नमो नमः माताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः रौद्राय पुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देमाय ज्योतिषां पतये नमः ज्योतिषाम्पतये नमः चामीकराभाया वह्नये विश्वकर्मणि नमस्तमोऽभिनिघ्नाय रमये लोकसाक्षिणे नाशयत्येष वै भूतम् तदैव सृजति प्रभुः पायत्येष तपत्येषा वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिष्ठितः एष एवाग्निहोत्रम् ये च फलं चैवाग्निहोत्रिणा वेदाश्च क्रतवश्चैव क्रतूनाम् फलमेव च यानि कृत्यानि लोकेषु सर्व एष प्रभुः सर्व एष रविः प्रभुः एवमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघवा पूजयस्त्वैनमेकाग्रहा देवदेवं जगत्पतिम् एतत् जत्वा युद्धेषु विजयिष्यसि युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वम् वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च एतच्छ्रुत्वा महाते जाः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जतु परम् हर्षमवाप्तवान् श्रीराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणम् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अथरविरवदम् निरीक्ष्य रामम् मुदितमनाः परमम् प्रहृष्यमाणः निशिचरपति संक्षयम् विदित्वा सुरगणमध्यगतो वचस्त्वरेति इत्याशे श्रीमद् रामायणे किये आदिकाव्ये युद्धकाण्डे पञ्चाधिकशततमः स्वर्गः